మంత్రోచ్చారణలతో అర్చించాల్సిందిగా మెదక్ జిల్లా గజ్వేల్కు చెందిన శ్రీ సామగోపాంగ వేద మహావిద్యాలయ విద్యార్థులను కోరుతున్నాం. అలాగే ప్రాంగణంలోని మహాశివలింగానికి ప్రదోషకాల అభిషేకం ప్రారంభించాల్సిందిగా రాజుస్వామి అర్చక బృందాన్ని కోరుతున్నాం. इंद्रो बृहस्पति शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवति धीनामवित्र्यवतु श्रीगुरुभ्यो नमः. प्रातरिन्द्रम् हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममुतरुद्रम् हुवेम प्रातर्जितम् भगमुग्रम् हुवेम वयम् पुत्रमदितेर्यो विधर्ता आद्रश्चिद्यं मन्यमानस्तुरश्चिद्राजाचिद्यं भगं भक्षेत्याः भगप्रणेतर्भगसत्यराधो भगेमां धियमुदभादन्नः भगप्रणो जययोभिरश्वैर्भगप्रन्नृभिन्नृवन्तस्यामा उदेदानीं भगवन्तस्यामोत प्रविद्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयं देवानां सुमतो स्याम भग एव भगवास्तु देवास्तेन वयं भगवन्तस्याम तन्त्वा भगसर्वैज्यो भगपुर एता भवेह. ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तत्सवितुः वरेण्यं भर्गः देवस्य धीमहि धियः यः नः प्रचोदयादिति प्रचोदयात् तत्सवितुः सवितुर्वरेण्यं वरेण्यं भर्गः भर्गो देवस्य धीमहि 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 धियो यः यो नः नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् तत्सवितुस्तत्तत्सवितुः सवितुर्वरेण्यं वरेण्यं सवितुः सवितुर्वरेण्यं वरेण्यं भर्गो भर्गो वरेण्यं वरेण्यं भर्गः भर्गो देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य धीमहि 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 धियो यो यो धियो धियो यः यो नो यो यो नः नः प्रचोदयात् प्रचोदयात् नो नः प्रचोदयात्
देवस्य भर्गो वरेण्यं वरेण्यं भर्गो देवस्य भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि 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 धियो यो यो धियो धियो यो नो नो यो धियो धियो यो नः यो नो नो यो नः प्रचोदयात् प्रचोदयात् नो यो नः प्रचोदयात् नः प्रचोदयात् प्रचोदयात् नो नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अतो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत